श्रीकिराताष्टकम्। अस्य श्रीकिरातशस्तुर्महामन्त्रस्य रेमन्तऋषिः देवी गायत्री छन्दः। श्रीकिरातशास्ता देवता ह्यां बीजं ह्रीं शक्तिं ह्रूं कीलकं श्रीकिरातशस्तुप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ ह्रां अङ्गुष्ठाभ्यां नमः, ॐ ह्रीं तर्जनीभ्यां नमः, ॐ ह्रूं मध्यमाभ्यां नमः, ॐ हैं अनामिकाभ्यां नमः, ॐ ह्रौं कनिष्ठिकाभ्यां नमः, ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ ह्रां हृदयाय नमः, ॐ ह्रीं शिरसे स्वाहा, ॐ ह्रूं शिखायै वषट्, ॐ ह्रैं कवचाय हुं, ॐ ह्रौं नेत्रत्रयाय वौषट्, ॐ ह्रः अस्राय फट् भूर्भुवस्तुवरोमिति दिग्बन्धः। ध्यानं कोदण्डं शशरं भुजेन भुजगेन्द्रभोगा भासावहन्, वानेन चुरिकां बिभच्छलने पक्षेण दक्षेण च कान्त्या निर्जितनीरदः पुरभिदः किरीडन् किराताकृते पुत्रोऽस्माकमनल्प निर्मलया च निर्मातु शर्मानिशं स्तोत्रम्। प्रत्यर्तिव्रातवक्षः स्थलरुधिर सुरापानमत्ता पृपष्कं चापे सन्धाय तिष्ठन् हृदयसरसिजे मामके तापहं तं पिच्छोतं संशरण्यः पशुपतितनयो नीरदाभः प्रसन्नो देवः पायादपायाच्च भरव पुरसौ सावधानः सदा नः। आकेटाय वनेचरस्य गिरिजासक्तस्य शम्भोः सुतः त्रातुं यो भुवनं पुरा समजनिख्यातः किराताकृतिः कोदण्डचुरिकाधरो धनरवः पिञ्चावतं सोज्ज्वलः सत्वं मामव सर्वदा रिपुगण त्रस्तं दयावारिदे यो मां पीडयति प्रसह्य सततं देहीत्यनन्याश्रयं भित्त्वा तस्य रिपोरुरः चुरिकया शाताग्रया दुर्मतेः देवत्वत्करपङ्कजोल्लसितया श्रीमत्किराताकृतेः तत्प्राणान्वितरान्तकाय भगवन् कालारिपुत्राञ्जसा विद्धो मन्मसु दुर्वचोभिरसतां सन्तप्रशल्योपमैः दृप्तानां द्विषतामशान्तमनसां खिन्नोऽस्मि यावद्भृशं तावत् त्वं चुरिकाशरासनधरश्चित्ते ममार्विर्भवन् स्वामिन् देवकिरातरूपशमय प्रत्यार्तिगर्वं क्षणात् हर्तुं वित्तमधर्मतो मम रताश्चोराश्च ये दुर्जना तेषां मर्मसु ताडयाशु विशिखैस्त्वत् कार्मुकान्निःसृतैः शास्तारं दिशतां किरातवपुषं सर्वार्थदं त्वामृते पश्यां यत्र पुरारिपुत्रशरणं नान्यं प्रपन्नोऽस्म्यहं यच्चः प्रेतपिशाचभूतनिवहाः दुःखप्रदा भीषणाः बाधन्ते नरशोणितोत्सुकधियो यो मां रिपुप्रेरिताः चापज्ञानिनदैस्त्वमीश सकलान् संहृत्य दृष्टग्रहान् गौरीशात्मच दैवतेश्वर किराताकार संरक्ष मां दोग्धुं ये निरातास्त्वमद्य पदपद्मैकान्तभक्ताय मे मायाच्छन्नकलेबराश्रुविशदानाद्यैः सदा कर्मभिः वश्यस्तम्भनमारणादिकुशल प्रारम्भदक्षाणरीन् दुष्टान् संहर देवदेव शबराकर त्रिलोकेश्वर तन्वा वा मनसा गिरापि सततं दोषं चिकीर्षत्फलं त्वत्पादप्रणतस्य निरापराधस्यापि ये मानवाः सर्वान् संहरतान् गिरीश सुतमे तापत्र यौघानपि त्वामेकं शबराकृते भयहरं नातं प्रपन्नोऽस्म्यहं क्लिष्टो राजभटैस्तदापि परिभूतोऽहं कुलैर्वैरिभिः शातैर्घोरतरैर्विपञ्चलनिधौ मग्रोऽस्मि दुःखातुरम् आहा किङ्करवै विभो शबरदेशं त्वामीष्टार्थदं वन्देऽहं परदैवतं कुरु कृपानाथात् बन्धो मयि स्तोत्रं यः
प्रजपेत् प्रशान्तकारणैर्नित्यं किराताष्टकं साचिप्रम्बशगान् करोति नृपतीना बद्धवैरानपि संहत्यात्मविरोधिनः किल जनान् दुष्टग्रहानप्यसौ यात्यन्ते यमदूतभीतिरहितो दिव्यां गतिं शाश्वतीम् इति श्रीकिराताष्टकम्।